नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथा काव्यस्य सप्तदशकथायाः विषये आलोचनां विधास्यामः। एतस्याः लघुकथायाः शीर्षकस्य नाम भवति अहंकारः एव विनाशस्य मूलकारणम्। तर्हि आगच्छन्तु तद्विषये आलोचनां कुर्मः। एकस्मिन् गुरुकुले 500 ब्रह्मचारिणः अध्ययनमकुर्वन्। आश्रमस्य आचार्यः सुयोग्यः विद्वान् सदाचारी च आसीत्। आश्रमस्य नियमपालनमेव छात्राणां परमधर्मः अभूत्। राजकुमारः भवतु उत दरिद्रो वा भवतु, तत्र सर्वेषां कृते नियमाः समानाः एव भवन्ति। शैत्यकाले 5 वादने आश्रमस्थाः सर्वे छात्राः उत्तिष्ठन्ति स्म। छात्रेषु प्रभाते 4 वादने उत्तिष्ठन्ति स्म। उत्थाय मंत्रजपादीन् कुर्वन्ति स्म। एकदा एकः छात्रः इत्युक्ते ब्रह्मचारी शैत्यकाले सर्वेभ्यः प्राक् उत्थाय प्रातःकालिकं मंत्रजपम् अकरोत्। अत्रान्तरे गुरुकुलस्य आचार्यः भ्रामं तं प्रति समागच्छत्। छात्रस्य मनसि अभिमानः आसीत्। अस्मात् स छात्रः अवदत्, गुरुवर्य पश्यन्तु कथमेते निद्रान्ति। प्रातःकालस्य कः महिमा इति एते नैव विदन्ति। अहं 4 वादने उत्थाय प्रार्थनां कुर्वन्नस्मि इति। शिष्यस्य एतादृशं वचनं निशम्य आचार्यः हसन् उवाच, भोः मूर्ख बालक, किं स्वसहपाठिनः निन्दयितुं पूर्वमेव उत्थितवान् त्वम् असि? अथवा भगवते धन्यवादं प्रदातुं जपं करोषि? त्वं स्वकर्तव्यं करोषि न वा इति निरीक्षितुम् अहमत्र आगच्छम्। यदि त्वं कर्तव्यं करोषि तर्हि धन्यवादं प्रदास्यामि इति। गुरुमुखात् एतादृशं वचनम् आकर्ण्य छात्रः चकितोऽभूत्। तदनु तदहंकारः दूरं गतः। आचार्यः शिष्यम् अवदत्, अहंकारः श्रियं हन्ति।
शिक्षा अतः अहंकारः सर्वेषां शोभां तथा कीर्तिं च विनाशयति। अद्य एतावत् पर्यन्तम् एतस्याः सप्तदशकथायाः विषये वयम् आलोचनां कृतवन्तः। श्वः अष्टादशकथायाः विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।